हृदयकमलमध्ये राजितं निर्विकल्पम् सदसदखिलभेदामेकस्वरूपम् प्रकृतिविकृतिशून्यम् नित्यमानन्दरूपम् प्रकृतिविकृतिशून्यम् नित्यमानन्दरूपम् विमलपरमहंसम् रामकृष्णं भजामः विमलपरमहंसं रामकृष्णं भजामः एकाशीत्युत्तर अष्टादशशततमवर्षस्य डिसेम्बर् मासस्य दशमः दिनाङ्कः शनिवासरः राजेन्द्रमित्रस्य गृहे परमहंसः राजेन्द्रमित्रः केशवसेनस्य सूचनानुसारं कल्कत्तास्थ स्वगृहे एकं सन्तोषकूटम् आयोजितवान् अस्ति तदर्थं परमहंसम् अनेकान् भक्तान भक्तान् विशेषतः ब्राह्मभक्तान् च आहूतवान् अस्ति केशवसेनादयः न आगच्छेयुः इति राजेन्द्रमित्रस्य चिन्ता दिनद्वयात् प्राक् ब्राह्मसमाजस्य प्रमुखव्यक्तिषु अन्यतमः अघोरनाथः इत्येषः सहसा मरणं प्राप्तवान् अतः केशवसेनादयः स्वस्य गृहस्य सन्तोषकूटं न आगच्छेयुः इति राजेन्द्रमित्रः चिन्ताग्रस्तः अस्ति तं दृष्ट्वा रामः तम् अवदत् एतदर्थं त्वं किमर्थम् एतावतीं चिन्तां करोषि केशवशेन न आगछति चेत तेन किं परमहंस आगछति किल सः सर्वदा समाधिस्थः भवति इति त्वं न जानासि वा सः भगवत् साक्षात्कारं प्राप्तवानस्ति अस्ति तस्य सान्निध्यादेव एषः सन्तोषकूटः जयप्रदः भवति इति केशवसेनं मेलितुं चिन्ताग्रस्तराजेन्द्रमित्रस्य गमनम् राजेन्द्रमित्रः रामम् इतोपि कतिपयाञ्च स्वेन साकं नीत्वा केशवसेनं मिलित्वा अघोरनाथस्य मरणाय सन्तापं सूचितवान् केशवसेनः राजेन्द्रमित्रम् अहं तव गृहस्य सन्तोषकूटं न आगच्छामि इति त्वां न सूचितवान् किल परमहंसः तत्र आगच्छति अतः कथं न आगच्छेयं निश्चयेन आगच्छामि इति अवोचत् केशवसेनप्रकोष्ठस्थपरमहंसभावचित्रस्य विषये केशवसेनस्य प्रकोष्ठस्य भित्तौ एकं भावचित्रं लम्बितमासीत् तत् समाध्यवस्थास्थपरमहंसस्य भावचित्रम् राजेन्द्रमित्रः चित्रम् अङ्गुल्या निर्दिश्य केशवसेनं बहवः सः चैतन्यदेवस्य अवतारः इति वदन्तः सन्ति केशवसेनः चित्रं प्रति दृष्ट्वा एतादृशसमाधिः येषु महम्मदचैतन्यदेवैः प्राप्तः आसीत् एषः समाधिः अतीवदुर्लभः मनमोहनगृहं स्टुडियो च गत्वा राजेन्द्रमित्रगृहागमनम् समयः त्रिवादनं परमहंसः मनमोहनस्य गृहम् आगतः अस्ति तत्र किञ्चित् कालं विश्राम्य उपाहारं स्वीकृतवान् अनन्तरं सुरेन्द्रः परमहंसं शकटेन बेङ्गाल् फोटोग्राफर् स्टुडियो नीतवान् तत्र तस्मै फोटोग्रफी विषये विवरणं दत्त्वा कथं सिल्वर् नैट्रेट् लेपनयुतकाचः चित्रम स्वीकरोति इति दर्शितम् तत्पश्चात् यदा तस्य फोटो स्वीकृतम् तदा सः सहसा समाधिस्थः अभवत् सम्प्रति परमहं सह राजेन्द्र मित्रस्य गृहं आगतः अस्ति तत्र केशवसेनः इतोपि न आगतवान् अस्ति परमहंसः भक्तैः साकं संलपन्नस्ति श्रीरामकृष्णः संसारे स्थित्वा अपि भगवत्साक्षात्कारं प्राप्तुं शक्यते किन्तु तत् अत्यन्तं कठिनं संसारिणां कृते बहूनि बन्धनानि सन्ति भगवतः कृपा यदि नास्ति तर्हि तेभ्यः बन्धनेभ्यः मुक्तिं प्राप्तुं तैः नैव शक्यते तस्य दर्शनं लभ्यते चेत् कापि चिन्ता न भवति तस्य दर्शनं प्राप्यते चेत् सर्वत्र निर्लिप्तता भवति परमहंसे सारं स्वीकृत्य निस्सारं त्यक्तुं सामर्थ्यं भवति